श्री गणेशाय नमः। जय भोलेनाथ, जय माता की। मेरे प्रिय साधकों, आपकी भक्ति की अटूट प्यास देखकर मन अत्यंत आनंदित है। एक मार्गदर्शक के रूप में आपकी श्रद्धा का मान रखते हुए मैं पुनः भगवान श्री हरि विष्णु के उन दिव्य 1000 नामों को बिना किसी संख्या या रुकावट के एक अखंड माला के रूप में यहाँ प्रस्तुत कर रहा हूँ। आज जया एकादशी की इस पावन बेला में इन नामों का स्मरण आपके जीवन से पिशाचत्व नकारात्मकता को नष्ट कर दैवीय प्रकाश भर देगा। श्री विष्णु सहस्रनाम पावन नामावली। विश्वम विष्णुवशकारो भूतभाव्य भवत्प्रभु भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः पुतात्मा परमात्मा च मुक्ताना परमागते अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरः च योगो योगविदनेता प्रधान पुरुषेश्वरः नारसिंहः श्रीमान केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिनिर्व्ययः संभवो भावनो भर्ता प्रभावः प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः प्रमेयो ऋषिकेशः पद्मभूमर् प्रभु विश्वकर्मा मनुस्त्वष्टः स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रिककुब्धां पवित्रं मंगलम परम ईशानः प्राणः प्राणो श्रेष्ठ प्रजापते हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रम क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरण शर्मा विश्वरेता प्रजाभवः आह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अजय सर्वेश्वर सिद्धः सिद्धे सर्वादिरच्युतः वृषकपिर्मयात्मा सर्वयोग विनिसृतः वसुर्वसुम्नः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृते रुद्रो बहुशिरा बभ्रुर्विश्वयोने शुचिश्रवा अमृता शाश्वता स्थाणुर्वरारोहो महात्मा सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद् व्यंगो वेदांगो वेदविद् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्ट्रश्चतुर्भुजः व्रजिष्णुर्भुजन् भोक्ता सहिष्णुजगदादिजः अनुभोविजयो जेता विश्वयोने पुनर्वसु उपेन्द्रो वामनः प्रांशुमोघः शुचिरुजितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो शक्तिनिधिर्महाद्युतेः निर्देश्यपो श्रीमान्मयात्मा महादृध्रिक् महेश्वासो महीभर्ता श्रीनिवासः सता गतेः अनिरुद्धः गोविंदो गोविदपतेः मरीचिर्मनो हसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुत्पाः पद्मनाभः प्रजापतेः अमृत्यो सर्वदृक्सिंहः संधाता सद्यमान स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषे निमिषे स्रग्वी वाचस्पतिरुदारधि अग्रनिग्रमणि श्रीमान न्यायो नेता समीर्न सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः आह संवर्तको वह निर्निलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्नरायणो नरः असंख्यो प्रमेयात्मा विशिष्टः शिष्टिकृत शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपवा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नेकरूप बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः हृद्धः स्पष्टाक्षरो मंत्रश्चन्द्रांशुर्भास्करद्युतेः अमृतांशुद्भावो भानुः शशबिन्दु सुरेश्वरः औषध जगतः सेतुः सत्यधर्मपराक्रमः भूतभाव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः योगादिकृद्युगावर्तो नेक्मायो महाश्नः अदृश्यो व्यक्तरूपश्च सहस्रजिन्नन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृष क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्रान्दो वास्वानुजः अपान्यधिरधिष्ठानं प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वर्दो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरंधरः अशोकस्तरंस्तारः शूरः शौरिज्ञेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीरभृत् महद्दिरिद्धो वृद्धात्मा महाक्षो गरुड्ध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हरः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताश्नः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणः कारणः कर्ता विकर्ता गहनो गुहः व्यवसाय व्यवस्थित स्थान प्रमाण बीजमव्ययम् अर्थोनर्थो महाकोशो महाभोगो महाधनः निर्व्यनः स्थविष्टिभूर्धर्म्युक् महामखः नक्षत्रनिर्नक्षत्री क्षमः क्षामसमीहनः यज्ञ इज्यो महेजस्य क्रतुः सत्रं सता गते सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रता सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वाप्नः स्ववशो व्यापी नैकात्मा नैकर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृत धर्मी सत्सत् क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनमेः सत्त्वस्थः सिन्धो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरात्नः शरीर भूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिण सोमपो मृत्पः सोमा पुरुजित पुरुषत्तमः विनयोजयः सत्यसन्धो दाशार्हः सात्वता पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिर्नन्तात्मा महोदधिष्योऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षेः कपिलाचार्य कृतज्ञो मेदिनीपतेः त्रिपदस्त्रिदशाध्यक्षो महाशिंगः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकान्दी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वार्गोजितः कृष्णो द्रयसिंकर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महाम्नाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगतिसत्तमः सुधन्वा खण्ड परशुर्दारुनो द्रविणप्रदः दिविस्पृक्सर्वद्रिग्व्यासो वाचस्पतिरयोनिजः त्रिसां सामगः साम निर्वाण भीष्टं भिषेक संन्यासप्रच्छमः शान्तो निष्ठा शान्ते परायणं शुभांगा शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः निवृत्ति निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपते श्रीमता वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधे श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वाक्षः स्वर्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नः संशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशुकः शोकनाशनः अर्चिष्मानर्चितः
कुंभो विशुद्धात्मा विश्वधनः अनिरुद्धो प्रतीर्थः प्रद्युम्नोमित विक्रमः कलनेमिनिः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामिकान्तः कृताग्मा निर्देश्य पूर्विष्णुवीरुनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोर्गः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुते स्तोतारन्प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नाम्यः मनोजवस्तीर्थक्रो वसुरिता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुम्ना हवे सद्गते सत्कृते सत्ता सद्भूते सत्प्रायणः शूरसेनो यदुश्रेष्ठः सन्निवासः स्वयामुनः भूतावासो वासुदेवः सर्वासुनिलयोनिलः दर्पः दर्पदो दृप्तो दुर्धरोऽथ प्रजितः विष्णुमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शतान्नैको नैकः सवकः किन्यत्तत्पद्मनुत्तमं लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्द्रान्दी वीरः विश्वमः शून्यो भृताशीर्चलश्चलः अमानी मान्दो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजोवृषो द्युतिधरः सर्वशस्त्रभूता वरः प्रग्रहो निग्रहो व्यग्रो नैक्षिङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतेः चतुरात्मा चतुर्भावश्चतुर्वेद्विदेकपात् समावर्तो निवृतात्मा दुर्जो दुरतिक्रमः दुर्भो दुर्मो दुर्गो दुरावासो दुरारेहा शुभांगो लोकसार्गः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृताग्मः उद्भावः सुन्दरः सुन्दो रत्ननभः सुलोचनः हर्को वात्सनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागतो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुताप्नः न्याग्रोधोदुम्बरोष्वत्तश्चानुरन्ध्रनिषुध्नः सहस्रार्चे सप्तजिह्वः सप्तधाः सप्तवाहनः अमूर्तिरन्वोचिन्त्यो भयकृद्भ्यनाशनः अनुबृहत्कृशः स्थूलो गुणनिर्गुणो महानधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः प्राजितः सर्वस्वो नियन्तान्यमुयमः सत्त्ववान् सात्विका सत्य सत्यधर्मप्रायणः अभिप्राय प्रियार्होरः प्रियकृत प्रीतिवर्धनः विहायस्य गतिर्ज्युते सुरुचिर्हुद्भुग्विभोरविर्विरोचिनः सूर्यसविता रविलोचनः अनन्तो हुद्भुग्भोक्ता सुखदो नैग्जोग्रजः निर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनात्मतमः कपिलः कपियव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः रौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दः शिशिरः शर्वरीकरः क्रूरः पेशलो दक्षो दक्षिणः क्षमिणः वरः विद्वत्तमो विद्भयः पुण्यश्रवन् कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तश्रीजितमन्युर्भयपः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः नादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरान्धः जन्नो जन्जन्मादिर्भीमो भीमप्रक्रमः आधारनिलयोधाता पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणः प्रणवः पनः प्रमाण प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युज्रातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञ यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादश्च आत्मयोनिः स्वयंजतो वैखानः साम्रायणः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभरिन्दन की चक्री शौण्धन्वा गदाधरः रथान्पनिरक्षोभ्यः सर्वप्रहरणायुधः। मेरे प्रिय साधकों, भगवान के ये 1000 नाम आपके घर के वातावरण को पवित्र कर देंगे। यदि यह नामावली आपके मन को शांत कर गई हो तो कृपया इसे लाइक करें, धर्म के पुण्य लाभ के लिए शेयर करें और कमेंट में ओम नमो नारायणाय लिखकर अपनी हाजिरी दें। हमारे भक्तिमय परिवार से सदैव जुड़े रहने के लिए चैनल को सब्सक्राइब जरूर करें।